विसहाय कामान्विता स्मरारिवरविष्टरा कुसुमबाणपाणैर्युता अनङ्गकुसुमादिभिः परिवृता च सिद्धैस्त्रिभिः कदम्बवनमध्यगा त्रिपुरसुन्दरि पातु नः। उद्दाम काम परमार्थ सरोज षण्ड चंड द्युति द्युतिमुपासित षट प्रकारां मोहद्वीपेन्द्र कदनोद्यत बोध सिंह लीला गुहां भगवतीं त्रिपुरां नमामि। पौर्णमासी शशधर इव यः प्रस्फुरन्निस्तरङ्गः चिद्व्योमस्फारनाद ऋषिविसरलसद्बिन्दुवक्त्रोर्मिमालम् आद्यस्पन्दस्वरूपी प्रथयति सघृतोङ्कारशुण्डः क्रियादृक् दन्त्यास्योऽयं हठाद्वः प्रदहतु दुरितं शक्तिजन्मा गणेशः। अनाद्यन्तोपराधीन स्वाधीन भुवनत्रयः जयत्यविरतो व्याप्तविश्वः कालो विनायकः। जी आचार्य चरण कमलेभ्यो नमो नमः। नारायण नारायण रम्यन्ते स्वामी चरण नारायण। एता ये घटार्गल इति नामधेयः अर्गलयन्त्रस्य। तो अर्गलयन्त्रस्य अक्षरलेखनप्रकारः आसीत्। अक्षरलेखनक्रमे अष्टाश अर्गलपदेन व्रियतकोष्ठाष्टकम् उच्यते। अर्गल इत्यनेन किम् अभिप्रेतम्? अष्टकोष्ठानाम् अर्गलम्। यदा तत् किञ्चित् साम्यं वर्तते। यथा द्वारादौ अर्गला इति नामधेयः कश्चित् यन्त्रविशेषः भवति येन पिहितः द्वारः तत्र पिहितं भवति। द्वारः कीलितं जायते। तद्वत् तत्र तस्य आकृतिसामान्यात् अष्टकोष्ठानाम् अपि अर्गलम् इति नामधेयः नाम वर्तते। तेषु आविर्भवतां हलद्वय हा ल ह य ह व ह र इतानाम् अक्षराणां पूर्वषट्कं वां भीं वां वं वां भीं भीं ॐ ॐ इत्यादि इति पदेन तत्र मन्ये सर्वत्र अष्टके तत्र षण्ढवर्ज्यं इव सर्वत्र ऊहनीयम्। पाश्चात्यषटकं ऐं हौं ह्रौं ह्रं ह्रः इत्यादि कोष्ठोद्यत चतुरस्रसम्बन्धाष्टकोष्ठेषु तत्र अस्य एकं चित्रमपि वर्तते। तत् चित्रम् अवलोक्य सुकरतया अवगतिः स्यात्। घटार्गलयन्त्रस्य जमीन् घटार्गलयन्त्रस्य एवं विधः चित्रं वर्तते। ये अस्य आरात् नहीं सन्निकटात् अवलोक्यताम्। अस्य यन्त्रस्य नाम भवति अर्गलयन्त्रं, घटार्गलयन्त्रम्। तो अत्र अष्टकोष्ठकानि सन्ति। उपरि त्रिशूलानाम् अधस्तात् 1 2 3 4 5 6 7 8 इति कृत्वा अष्टकोणानाम् एव अष्टकोष्ठाष्टकानां नाम भवति अर्गलः। तेषु आविर्भवताम् कोष्ठोद्यत तत्र एकैकस्मिन् कोष्ठे 2 2 3 इति क्रमेण पाश्चात्य पूर्व इत्यादि पूर्वादिदिक्षु कोष्ठेषु एतेषाम् अक्षराणाम् अविधानं भवति। तदनन्तरकोष्ठद्वन्द्वेषु दुन्दुभ्याकारेषु दुन्दुभिः यदि उपरिष्टात् ये डमरूकसदृशं भवति दुन्दुभिः तत्तत्ताकारेषु युगलाष्टाक्षरं अष्टाक्षरम् इत्यर्थः। युगलम् अष्टद्विगुणितं भवति 16 अक्षराणि। तादृशं षोडशाक्षरं बहिश्च इति कर्णिका बहिः एतान् विलिखेत। मायोपेतात्मयुगस्वरमिलित लसत्केसरं माया उपेत आत्मयुग्मम्
आत्मयुग्मम् आत्मस्वर भवति हकार सकार इत्यस्य आत्माक्षरं यदि अस्मिन्नेव आत्माक्षराणि भवन्ति यदि अस्मिन्नेव आत्माक्षराणि सन्ति तर्हि भवति यदि अस्मिन्नेव भवति आत्माक्षराणि आत्माष्टाक्षर ह्रीं हंसः इत्यस्य तत्र आत्माष्टाक्षर इति नामधेयः भवति किन्तु अत्र टीकाकारेण ईम् इत्येव स्वीकृतम् माया ईम् आत्मा हंसः मायोपीतात्मना युगोस्वरेण च इत्यर्थः तत्र युगोस्वराः दलमूलग्रन्थिषु लेखनीयाः ग्रन्थयोर्मध्ये हकारसकारौ तयोर्मध्ये माया तत्र अस्मदादिभिः ये अस्मदादिभिः अस्य अवसरे किं विशेषार्घ्यस्थापनावसरे तत्र किं भवति अस्माकं हकार सकार इति अस्य अन्तराले तत्र तुरीयस्वरं सानुस्वारः लेखनीयं भवति अतैव मतान्तरेण अस्यैव आत्माष्टाक्षर यद्वा आत्माक्षर इति पर्यायः भवति ग्रन्थयोर्मध्ये हकारसकारौ तयोर्मध्ये माया इति लेखनप्रकारः तत्र माया इति ककारलकारवर्जा हकारलकारवर्जा अपि माया ई एव भवति तत्र पदमबाह्ये पाशाङ्कुशावृत्तिः तत्र पाशाङ्कुश इत्यनेन तत्र पाशाङ्कुशानाम् आकृतयः न उल्लेखनीयः पाशः भवति आम् अङ्कुशः भवति क्रौम् इष्टं फलं भद्रं घटयति इष्टफलभद्रघटम् घटयन्त्रस्य घटार्गल इष्टफलद घटः और फलभद्र इष्टफलभद्र घटम एवं बहुविधा घटार्गल यंत्राणि सन्ति प्राक् प्रत्यग् इति व्याख्यातं तथा मंत्री इति यंत्रजीवादिसूचितम् ये भवता पठ्यते शिवम मणिजी 55 तमे पृष्ठे 11 पटलः अनुलोम विलोम गतैः प्रविष्टयेदक्षरैश्च तद्बाह्यैः तदनुघटेन सरोजस्थितेन तद्वद्वक्त्रे अम्बुजं च लिखेत ये सन्ति मणिजी क्वचित् प्रस्थिता वा बिन्दन्तिका प्रतिष्ठा संदिष्टा पाशबीजमिति मुनिभिः पाशबीजं किं बिन्दन्तिका प्रतिष्ठा प्रतिष्ठा भवति आम् आकारः तस्य सानुस्वारः आकारः भवति पाशबीजमुनिभिः निजभूः दहनाप्यायिनी शशधरखण्डान्वितोऽङ्कुशो भवति अंकुशः किं भवति निजभूर्दहनककार रकार आप्यायिनी औंकार शशधरखण्डः अनुस्वारः भवति क्रौम् अंकुशबीजम् पाशश्रीशक्तिस्मरमन्मथ शक्तीन्दिराङ्कुशश्चेति एवं कामिनी रञ्जनी तद्वयमपरं तिहाष्टावर्णं स्यात् पाशः आम् श्री शक्तिः ह्रीं स्मरः क्लीं मनमथः शक्तिः इंदिरा अंकुशः एतेषां कामिनी रञ्जिनी तद्वयम् एवं कामिनी रञ्जिनी भवति कामिनी रञ्जिनी कामिनी रञ्जिनी पुनः क्लीमेव तावत् प्रतीयते यद्वा ईङ्कारः अस्य एकः मम पार्श्वे हिन्दीभाषानुवादः वर्तते अस्मिन् अवलोकयामस्तावत् किं लिखितुम्
एकं कामिनिरञ्जनी, एकं कामिनिरञ्जनी सप्तम्यन्तं वर्तते। एकं कामिनीरञ्जनं षड्त्रिंशत्तमः। एवं पाशश्री शक्ति स्मरमन्मथ शक्ति इंदिरांकुशाश्चेति एकं कामिनीरञ्जनं रञ्जिनी ठद्वयम् अपरं द्विहष्टवर्णं स्यात्। अत्र भुवनेश्वर्याः अष्टार्णमन्त्रः पाशश्री शक्ति स्मर स्मर शक्ति श्री अंकुश अर्थात आंग ह्रीं श्रीं क्लीं क्लीं ह्रीं श्रीं क्रों। तत्र कामिनी रञ्जिनी ठद्वयम् अत्र ठः ठः इति ठद्वयम् इति अष्टारमन्त्रं भुवनेश्वर्याः। यः अपि सम्यक् न अनुवेदितम्। तो यद्वा अंकुश मंत्रम पाश मंत्र और भुवनेश्वर्याः मंत्रम यतोहि आम पूर्वम आम ह्रीम इति दिविः संपुट्यता मध्ये भुवनेश्वरी भवति। तो आम हृल्लेखायाः इति स्थाने यत्र पुरा ये एक यस्य मन्त्रस्य उल्लेखः आसीत् तस्य जपेन यत् तत् दीपादिरहिता अपि गृहे गृहं ज्वाज्वल्यमानं भवति तत्र भवति आम ह्रीं क्रों। तो क्रोम बीजम इव कामिनी रंजनी ठद्वयम् अपरं तु इह अष्टवर्णं स्यात्। पाशः आम श्रीं ह्रीं क्लीं पुनः क्लीं पुनः ह्रीं पुनः इंदिरा श्रीं अंकुशः क्रोम एकम। तो अत्र एकम इति मन्ये कश्चित् अत्र एवम् इति स्यात् चेत् तो अस्य अर्थः सम्यक् लगति। पश्यामस्मिन् अन्यत्र मातृकासु कश्चित् पाठभेदः अस्मिन् टिप्पण्यां न प्रदत्तं। मम अत्र एवं स्फुरति यदि एकम् इति स्थाने एवं स्यात् तर्हि तु अस्य अर्थः सम्यक् लगति। यदि एकं कामिनी बीजं कामिनी रञ्जिनी ठद्वयमपरं तु हि अष्टवर्णं स्यात् तर्हि वर्णानां संख्या अपि अष्टवर्णं न भवति, अधिकं भवति। और कामिनी रञ्जिनी इति एवं एवं कामिनी रञ्जिनी कामिनी रञ्जिनी अर्थात् कामिनीनां योषिदादीनां मनोहरः चेतोहरः खद्वयम् अपरं तु इह अष्टवर्णं भवति। यद्वा एकं कामिनीरञ्जनम् उपरि उक्तं यत् पाशश्री शक्ति स्मरमन्मथ इत्यादि अष्टाक्षरम् और द्वितीयं भवति अपरं ठद्वयम् अपर कामिनी रञ्जिनी ठाठा स्वाहा इति अकामिनी रञ्जिनी स्वाहा इति वा रञ्जिनी इति अष्टवर्णं स्यात्। तच्च विसङ्गतं तत् मन्त्राक्षराणां संख्या यथोक्तं न भवति। अस्तु तावत्। अथ गौरी रुद्रदयिते योगेश्वरी सकवचास्त्रिठद्वितयैः बीजादिकमिदमुक्तं शाक्तेयं षोडशाक्षरं मंत्रम्। तो बीजादिकम इदम मुक्तम बीजपूर्वकम गौरी रुद्र दयिते योगेश्वरी और सकवच अस्त्राय फट्। तो एवं षोडशाक्षरं मंत्रम बीजयुक्तं भवति। गौरी रुद्र दयिते योगेश्वरी कवचम अस्त्र अस्त्राय फट् हुम कवचाय हुम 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 अस्त्र हुम फट् स्वाहा हुम फट् स्वाहा इति युक्तं। ये गौरी रुद्रदयित मंत्रम षोडशाक्षरं भवति भुवनेश्वरी अंबिकाया इति कृतदलसभूषितमतिरुचिरं लोकनयन चित्तहरं कृत्वोज्ज्वलमथ मंडलानि पीठाद्यं पुरैव परिपूज्य। तो एवं कृतदलं कृत अष्टदल इत्यादिकं
परिपूज्य तत्र वर्णाक्षरादिभिः सुभूषितम् अतिरुचिरं लोकनयनचित्तहरं, ये लोकानां ये दर्शनेनैव यन्त्रस्य लोकानां चेतांसि प्रसीदन्ति तादृशं चित्तहरं यन्त्रं विलिख्य उज्ज्वलमथ मण्डलम् उज्ज्वलं मण्डलं निर्माय तत् मण्डले अत्र अभिषेकादिविधौ दीक्षाकर्मणि तादृशम् एव मण्डलं निर्माय पीठादिकं निर्माय पुरैव परिपूज्य अस्य पूजनादिकं विधाय पूर्वोक्तैः क्वाथैः पूर्वोक्तं पूर्वोक्तः क्वाथः किं मंत्राक्षर औषधि मंत्राक्षर वर्णाक्षर औषधि पर्णादिभिः क्वथितैः यज्जलं निर्मीयते तेन कलशं पूजयेत् ईदृशं मन्त्रं विलिख्य तस्य मध्ये कलशं संस्थाप्य तेन कलशं पूरयेत् अत्र पूजयेत् कलशम् इति स्थाने आपूर्य पूरयेत् तदनन्तरं पूजयेत् हृल्लेखाद्यङ्गौ मातृसुरेशादिकौ सकुलिशादि आदौ हृदये हृदये हृलेखादि अंगानि हृलेखाय अंगानि ह्रां ह्रीं ह्रूं ह्रैं ह्रौं ह्रः अंगानि मातृकाणां सुरेन्द्राग्नियमनिरति वरुण वायु कुबेर सोम ईशान ब्रह्मा अनन्तः येषाम् आयुधानि वज्रदण्ड वज्रगण्ड वज्र शक्ति दण्ड खड्ग पाशाङ्कुश गदा कुबेर पक्षे गदा सोम पक्षे शङ्खः त्रिशूलं कमण्डलुः पदमश्च चक्रं च तो एतेषां मातृका सुरेशादीन् येषाम् आयुधानि सम्पूज्य देवीं कलशं मनु शुभैरगन्धैः पुष्पादिकैस्तां दध्याज्य सम्पूज्य देवीं सम्पूज्य कलशं सम्पूज्य शुभैर्गन्धपुष्पादिभिः तां दध्यात् दधि दध्याज्य क्षौद्रसिक्तैः त्रिशतमदपृथक् दुग्धवीरूत्म वीरूत् समिद्भिः दुग्ध वीरुधः वीरुधः ये कश्चित् पादपविशेषः वृक्षविशेषः भवति येषां समिद्भिः दधि आज्य क्षौद्रादिभिः सिक्तं 30 समिद्भिः हुत्वा आदौ पूजनं तदनन्तरं दिव्याः पूजनं शुभैर्गन्धपुष्पादिभिः निषिद्धान् परिवर्ज्य निषिद्धान् परिवर्ज्य विहितेभ्यः पुष्पेभ्यः पूज्य सम्पूज्य तदनन्तरं दधि मधु क्षौद्र भवति क्षौद्रायिणी क्षौद्रं क्वचित् क्षौद्रं मधुपर्यायः अपि भवति किम् क्षौद्रं भवति ये गोस्तनी इत्यस्य ये किस्मिस् इति देशभाषायां क्षौद्रं मधु इत्यस्यपि क्वचित् पर्यायत्वेन स्वीक्रियते क्षौद्रसिक्तैः 13 दुग्धविरुत् भवति क्षीरकण्टकयस्येभ्यः वृक्षेभ्यः खण्डनेन क्षीरं निस्सरति ते दुग्धवृक्षेभ्यः दुग्धवृक्षाणां समिद्भिः हुनेत हुत्वा दत्वा सुवर्णांशुकपशुधरणी दक्षिणार्थं द्विजेभ्यः सुवर्णम् अंशुकं वस्त्रम् अंशुकं पशुः गावः धरणी धरणी नाम ये पृथ्वी गोदानं भूदानम् इत्यादि ब्राह्मणेभ्यः दत्वा आचार्यवर्यं सम्पूज्य वसुविरमलधीः तत्र तदैव किमासीत् स्वच्छन्दतन्त्रोक्तं सर्वस्वं दद्यात् आचार्याय तैजसं गुरवे दद्यात् सर्वस्वं गुरवे दद्यात् नो चेतर्धं तु दद्यादेव ततोपि तावद् दातुम् अशक्तः स्यात् चेत् चतुर्थांशं दद्यात् ततो न्यूनं तु नैव दद्यात् सर्वस्वं गुरवे दत्तात् गुरुभिः यद्दीयते तस्य तु धनादिभिः दक्षिणादिभिः तत् क्रेतुं न शक्यते सम्पूज्याचार्यवर्यं वसुभिः धनादिभिः अमलधीः संयतात्मा अभिषिञ्चेत अतिहापि कर्तरि किं भवति कर्तरि अभिप्रायेण अभिषिञ्चेत आचार्यः शिष्यम् अभिषिञ्चेत इति कृतकलशोऽयं सिच्यते येन पुंसा
स भवति करिरेनं नित्यमालिङ्गितश्रीः। तो सः करिः श्रीत करिरेणं स भवति करिः करिः भवति हस्ति अस्तीत्यादिभिः और एनः भवति घोटकः स भवति करिरेणं आलिङ्गति श्रीतं न जहाति अस्ति तत्र अस्य एकः मन्त्रमपि वर्तते सम्पत्सरस्वत्याः अनेक कोटि मातंग गजाश्वरथ पत्तिभिः सेविताम् अरुणाकारां ध्यायेत् संपत् सरस्वती। तादृशी संपद सरस्वती तम साधकम आलिंगति अर्थात न करानीमपि जहाति। धन दिन रजनी शयी तुल्य तेजा महिमना निरुपम रचितौ सौ देहिनां स्यात् पुरोगः। तो केवलं माढ्य एव न भवति, सः धन कुबेरेण समद्युतिमान् भवति, सूर्य तेजस्वी भवति और चंद्र द्युतिमान् भवति, चंद्रमसः तुल्यं द्युतिमान् भवति। तेजसा तेजसा तेजा महिम्ना स्वमहिम तस्य महिमा अतिशेरते तान् अतिशेरते। निरुपमचरितोऽसौ देहिनां स्यात् पुरोगः अर्थात राज्यं प्राप्नोति। मायांकितं तिलकितं तरुणेन्दु श्रोण नादैरमन्दमिह राज्यमसौ भुनक्ति। कृतकलशो किल कलशो यम एवं घटयंत्रं निर्माय ये घटयंत्रस्य अंतिमः यः पर्यायः आसीत् तादृशं यन्त्रं निर्माय तत्र भगवतीं कलशं सम्पूज्य भगवतीं सादौ भगवतीं सम्पूज्य तदनन्तरं कलशं सम्पूज्य तेन कलशेन यस्य अभिषेकः क्रियते सब एवं विधः मनुष्येषु अन्यतमः भवति। ये देहिनां स्यात् पुरोगः नाम सा राजा मनुष्येषु अन्यतमः भवति इति ब्राह्मणोक्त्या स मनुष्येषु अन्यतमः जायते अर्थात राजा भवति। तो कलशः इत्यस्य अत्र नैरुक्तिकी व्युत्पत्तिः प्रस्तूयते पद्मपादाचार्येण विवरण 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 प्रपञ्चसारविवरणकारेण। कलाः क्षीरते यस्मिन् परे संविद्रूपे तेजसि स कलशः। कलशः कलाः क्षीरते यस्मिन् परे संविद्रूपे तेजसि तस्य नाम भवति कलशः। अथवा कलशो यस्मिन् घटे स तथोक्तः। तो घटकलशयोः आचार्य तत्र पर्यायत्वेन कृतकलशोऽयं घटः एवं यस्मिन् पूजादिकं विहितं कलानाम् आवाहनं जातं स घटः कलश इति नामधेयः स्यात्। स्वात्मनि येन पुंसा स भवति कविरित्यादि क्रमेण योज्यं। कविश्च भवति अर्थात सः तस्य सारस्वतम् अपि जायते, आढ्यः अपि भवति, राजकल्पश्च स विराजते। शिष्यस्यैव अभिषेककर्तृत्वम् आचार्यस्तु तेन प्रयुक्तः करोति। तो अत्र येषां मते शिष्यस्य अभिषेककर्तृत्वं शिष्येन अभिषेकः क्रियते, आचार्यस्तु तेन प्रयुक्तः करोति। तो अभिषेककर्तृत्वम् इति कर्तर्यतः किं भवति, कर्तरि अभिप्रायेण स्वरितं यतः कर्तृभिप्रायेण इहापि तम उपनयीत अर्थात अभिषिञ्चेत। तत्र पद्मपादाचार्य मते शिष्यस्यैव अभिषेककर्तृत्वम्। तो अत्र षष्ठी विभक्तिः शिष्यस्य अभिषेकः अस्मिन् अर्थे स्यात्। आचार्यस्तु तेन प्रयुक्तः करोति। शिष्येन प्रयुक्तः नाम अत्र यतो हि आचार्याः तत्र आचार्याः प्रयोक्तुं न शक्यन्ते, अप्रार्थिताः अभ्यर्थिताः। अभिषेककर्तृत्वं शिष्यस्य अभिषेककर्तृत्वं आचार्यस्य कर्तृत्वम्। आचार्यस्य कर्तृष्यः अभिषिच्यते और आचार्यः अभिषेचते। अभिषेचते अभिषेचते इति साधुप्रयोगः रामचंद्र शर्मा महाभाग।
आचार्य अविषिञ्चति इत्येव तत्र मन्ये परस्मैप्रयोगः एव गृहीतः भवति। आचार्यः अभिषिञ्चति, एवं शिष्यः अभिषिच्यते। एवं वो अस्मिन् शिष्यस्य एव अभिषेककर्तृत्वं षष्ठीविभक्तिः कस्मिन् अर्थे भवति? तत्र मन्ये शिष्यस्य अभिषेककर्तृत्वम् अभिषेकप्रयुक्तकर्तृत्वं तत्र यदि आचार्ये तर्हि शिष्यस्य कर्मत्वमेव गृहीतमानं गृह्यते। कर्मत्वमात् एवं षष्ठी शिष्यस्य कर्मणि भवति। शिष्यस्यैव अभिषेककर्तृत्वम् आचार्यस्तु तेन प्रयुक्तः करोति। ये तत्र यद् स्वयं स्वात्मानो विषिञ्चेत इति तु अत्र दीक्षादिप्रसङ्गे विसङ्गतम्। एवम् अतएव तत्र कर्तृत्वं सङ्कल्पकृतं शिष्यस्यैव आचार्येषु तत्प्रयुक्तः तं तत्र अनुभावयति इत्येव अर्थः। एवं जपेच्छन् चतुर्विंशतिलक्षम् एवं सुयन्त्रितो मन्त्रवरं यथावत् अविश्यभोजी परिपूर्णसङ्ख्ये जपे पुनर्होमविधिर्विधेयः। तदनन्तरम् अस्य यन्त्र अत्र ये केचन मन्त्राः भुवनेश्वरी अम्बिकायाः यानि ये मन्त्राः अत्र उल्लिखितानि येषाम् उद्धारः अत्र कृतं तेषु कस्य चतुर्विंशति अक्षरमन्त्रस्य तावत् अक्षरलक्षपरिमितं जपं कुर्यात्। हविष्यासि हविष्यासि भवति तत्र तावत् तद्दशांशं हुत्वा और तस्य विघसं हविषि यज्ञशेषम् अश्नन् भवति हविष्यासि। क्वचित् हविष्यान्नम् अपि हविष्यासि इति उक्तं। पयः सक्तु फलमूलादि अशनं येन क्रियते स च हविष्यासि इति पदेन निर्दिश्यते। किन्तु अत्र यतोहि होमविधिः अग्रे वक्ष्यति तो हविष्यासि सन् परिपूर्णसङ्ख्ये जपे पुनर्होमविधिर्विधेयः। तो सर्वान्ते होमः अत्र विधीयते। प्रतिदिनम् आहनिकं होमस्य अत्र प्रसङ्गः नास्ति। अत एव अत्र हविष्यासि इति पदेन पयासक्तु फलमूलाशनं यत्किमपि हविष्यं भवति तादृशम् अन्नम् अश्नन् चतुर्विंशतिलक्षपरिमितं जपं कुर्यात्। पयोद्रुमाणां च समित् 6,000 क्षीरवृक्षाणां 6,000 समिधामादाय दधिक्षौत्रघृता दधि क्षौद्रम् अत्र माक्षिकं मधु दधि मधु घृतावसिक्तं तिलैश्च तावद् जुह्यात् पयोक्तैर्द्विजोत्तमान् अभ्यवहारयेत् च। तदनन्तरं ब्राह्मणभोजनादिकं कुर्यात् कारयेत्। गुरुमपि परिपूज्य काञ्चनाद्यैर्जपतु च मन्त्रमथो सहस्रमात्रं भजत च दिनशो अमुमर्चनाय विधिविहितं विधिमादरेण भूयः। काञ्चनादिभिः हिरण्यदक्षिणादिदानेन गुरूणां पूजनं विधाय यः सहस्रमात्रं मन्त्रं प्रत्यहं जपति अर्थात पुरश्चरणं विधाय तदनन्तरं यः प्रतिदिनम् एकसहस्रमन्त्रं जपति तद्दिनशो अमुमर्जनाया विहितं विधिमादरेण भूयः संक्षेपतो निगदितो विधिरर्जनाय तत्र ये या विस्तीर्णा विधिः आसीत् तं विहाय संक्षेपतः या विधि प्रतिदिनं करणीयम् आहने लघु अर्चनापूर्वकं यः एकसहस्रं मन्त्रं प्रतिदिनं जपति प्रक्तेरयं सकल संस्मृति संसृतिमोचनाय कान्त्यै श्रियै च यशसे जनरञ्जनाय सिद्ध्यै प्रसिद्धमहसोऽस्य परस्य धाम्नः। तो एवं संक्षेपार्चनं कुर्वाणः प्रतिदिनम् उक्तमन्त्रस्य 1,000 मात्रं यः प्रतिदिनं जपं करोति सः कान्तिमान् भवति। तस्य श्री च तस्य पार्श्वे भवति यशश्च जागरति और जनाश्च तं स सर्वेषां प्रियः भवति। सिद्ध्यै प्रसिद्धिमहसोऽस्य परं तथा सिद्धिः अपि भवति और प्रसिद्धिश्च भवति। अणिमादिसिद्धीनामपि लाभः भवति लोके तस्य ख्यातिरपि वर्धते। गजमृदमदकाश्मीरैर्मन्त्रितमः सुरभिगोचनोपेतैः विलिखेदलक्तकसालुलितैः यन्त्राणि सकलकार्यार्थी। उपरि यत् यन्त्राणि घटयन्त्रम्
और अन्यानि अपि यानि यन्त्राणि पुरा उत उपरि येषां निरूपणं जातं तेषां लेखनं कथं क्रियते गजमृद गजमद गजमद इति भवति गजमद मृगमद कस्तूरी काश्मीर केसरः पंजरम तेन मंत्रिततमः सुरभि रोचना गोरोचना इत्यादिभिः अलक तक ये लाख चपड़ा हुआ देशभाषायाम् अलक तक तस्य रसेन अलुलितैः यन्त्राणि अलुलितैः क्वचित् छिन्नं भिन्नं वक्ररेखान्वितं न स्यात् विवक्ररेखी दरिद्री स्यात् छिन्नरेखस्तु किं पाठकी न जाने कि एवं यन्त्रलेखने क्वचित् एवं विधा वाक्यम् आयाति ऋजुरेखः ऋजुरेखस्तु सिद्धि स्यात् वक्ररेखी दरिद्री स्यात् यद् लेखनादौ यदि यत्र त्रिकोणे ऋजुरेखा करणीयं तद् यदि रेखायां वक्रता आयाति तेन महद्दारिद्र्यं भवति तो एवं अलुलितैर्यन्त्राणि सकलकार्यार्थी यन्त्राणि लिखित्वा तस्य धारणार्थम् अपि भवति पूजनार्थम् अपि भवति और केवलं राज्ञा पटुसंयुतया सपाशशक्त्यङ्कुशेन मन्त्रेण साध्यक्तया अभिजुह्वन् निर्ष्युर निष्युरवशीमथो वशी वशयेत निशि यदि एवं विधं यन्त्रं विलिख्य वह्नौ तस्य आहुतिः दद्यात् यद्वा राज्ञा पटुसंयुतया सपाशङ्कुशमन्त्रेण साध्वक्तया अस्य पाश अंकुश मंत्रेण मध्ये साध्यं लिखित्वा आम तदनन्तरं ह्रीं तदनन्तरं क्रों तस्य अधस्तात् अमुकीम् अमुकं वा वशमाने इति लिखित्वा यः रात्रौ वह्नौ जुह्यात् स उर्वशीम् अपि वशं नयेत् उर्वशी नाम अप्सराम् अपि वशं कुर्यात् लौकिकीनां मानुषीणां तु का कथा एभिर्विधानैर्भुवनेश्वरीं तां समर्ज्य सिद्धै तु जपं शमन्त्री स्तुत्यानया स्तौतु सदा समग्रप्रीत्यै समस्तार्ति विभञ्जिकायाः उपर्युक्तविधानेन अत्र टीकां मध्ये श्यामः इति समीरितविधानानन्तरं सकलदुःखनाशिनीं परसंविद्रूपां शक्तिम् अचलया भक्त्या अभ्यर्च्य मंत्री स्तुतिमपि पठेदित्याह एभिर्विधानैः मंत्री यह भगवतीं भुवनेश्वरी अंबिकां समर्चयेत सदा समग्र प्रीत्यै समस्तार्ति विभञ्जिकायाः सिद्ध्यै अस्य अर्चना जप और स्तुति अनया स्तुत्या स्तौतु ये स्तुति का अग्रे वक्ष्यते अग्रे ये द्वादशमे पटले भुवनेश्वरी मातुः स्तुतिर्वर्तते ये गुणकारी प्रभावशाली स्तुतिर्वर्तते अस्यापि ये प्रत्यहं आनिकादौ ये अनया रीत्या पराम्बिकां स्तोतुम् इच्छन्ति ते तेषां तेपि अस्य स्तोतुं यतो हि अस्मिन् ये अस्मिन् क्रमे भुवनेश्वरी क्रमे येषां दीक्षा नास्ति तेपि अनेन स्तोत्रेण अनुरूपं फलं प्राप्नुवन्ति इति अन्यत्र याचितुमण्डनन्यायेन तत्र पद्मपादाचार्य किं नामधेयः पद्मपादाचार्य वर्यस्य अन्यत्र स्तोत्रादौ एवं लिखितम् अस्य अस्य अध्ययनं श्वः भविष्यति इति पद्मपादाचार्यकृते प्रपञ्चसारविवरणे 11 पटलः प्रसीद प्रपञ्चस्वरूपे प्रधाने प्रकृत्यात्मिके प्राणिनां प्राणसंज्ञे प्रणोतुं प्रभो प्रारभे प्राञ्जलिस्त्वां प्रकृत्या प्रकृत्यै प्रकाम प्रवृत्यै स्तुतिर्वाक्यबद्धा पदात्मैव वाक्यं पदं त्वक्षरात्माक्षरं तं महेशि ध्रुवं त्वां त्वमेवाक्षरैस्तन्मयैस्तौ मयैः स्तौष्यसि स्त्वन्मयी वाक्प्रवृत्तिर्यतः स्यात् यस्य भुजङ्गप्रयाद छन्दे ये बहु प्रभाववती स्तुतिर्वर्तते ओम नमो हम पदार्थाय लोकानां सिद्धिहेतवे सच्चिदानंदरूपाय शिवाय परमात्मने पृथ्वीधराचार्यः
श्रीधराचार्यवर्येण तत्र सर्वान्ते लिखितं दीक्षाविहीनोऽपि अनवाप्य मन्त्रः, अर्थात् भगवत्याः सर्वाणि रूपाणि एकैव भगवत्या रूपाणि सन्ति, विद्या समस्ता स्तवदेवी भेदा स्त्रियः समस्ता सकला जगत्सु त्वयैकया पूरितमं मयि तत्काते स्तुतिस्तम्भ्य परापरोक्ति। तो अनया रीत्या अन्यासु विद्यासु दीक्षिताः अपि यदि अनया स्तुत्या भगवतीम् आराधयेत् चेत् तस्यापि अनुरूपं फलं भवति। ये भक्त्या किं दीक्षाविहीनोऽपि अनवाप्तमन्त्रः इत्यस्य अयमेव अर्थः। अच्छा जी, ये बॉबी भट्ट निर्गता किं नामधेय? जी जी स्वामी चरण, जी स्वामी चरण। नहीं, अपरः किम् आसीत्? त्रिपाठी, मणिमय मणि मणि त्रिपाठी। मणिजी अत्र न सन्ति, क्वचित् प्रस्थिता यात्रायां भविष्यति। जी उदाहरणात् द्वादशध्यानं दिव्यालोकप्रवृत्तिदं समाधिरणिमादीनां द्वादशैतानि कारणम् इति प्राणायामम् आरभ्य एकमात्रा भवति। जानोः परिक्रमणं कृत्वा एकचूटिकादानं भवति द्वादशमात्रा। तो तावत् परिमितेन कुम्भकेन एकः प्रत्याहारः भवति। द्वादश प्रत्याहारेण, प्रत्याहारस्य यद्यपि अत्र अस्मिन् धारणायाम् एव प्रत्याहारः अपि तत्र अन्तर्भूतं, द्वादशधारणानां भवति दिव्यालोकप्रवृत्तिदं ध्यानं, न ध्यानं। द्वादशधारणानाम् एकं ध्यानं, द्वादशसङ्ख्यापरिमितस्य ध्यानेन एक द्वादशमात्रा परिमिता समाधिर्भवति। तो समाधि अनिमादीनां द्वादशैतानि कारणम्। तो एवं द्वादश द्वादश कृत्वा ये द्वादशमात्राः भवन्ति। एकैकमात्रा एकस्मिन् मात्रायां द्वादश त्रुटयः भवन्ति अथवा द्वादश किं भवन्ति, एकनिमेषे एकस्मिन् निमेषे 8 मात्राः भवन्ति। द्वादशभिः सगर्वैः कुम्भकैर्धारणापूर्वमुक्ता ताश्च द्वादश ध्यानं ज्ञेयं तच्च दिव्यामलौकिकीम् आलोकप्रवृत्तिं प्रकाश आविर्भूतिं ददाति इति दिव्यालोकप्रवृत्तिदम् इति तदभ्यासस्य फलम् उक्तम्। एतानि द्वादश ध्यानानि समाधिरित्युच्यते। स तु अणिमादिसिद्धि अणिमादि दिव्यसिद्धिकारणम्। अणिमादीनाम् अत्र दिव्यसिद्धि, अणिमा, लघिमा, महिमा, ईशित्व, असित्व, प्रागम, भुक्ति, इच्छा प्राप्ति, सर्वकाम एतासां दिव्यसिद्धि इति नाम भवति। साधारणास्तु ये आकाशगमनादिसिद्धयः अतीव अवरः अभ्यस्तैवं विदसमाधिरणिमाद्य आविर्भावः भवति। तो अत्र उत्तरोत्तरासु भूमिकासु आरूढस्य अधस्तनीयानां भूमिकानां नैरवीक्षम् अस्मिन् 50तमे श्लोके प्रतिपादितं। प्राणायामं विनाप्येवं वश्यात्मा चेतसि स्थिता समभ्यस्यन्नवाप्नोति गुणानुक्तान् अनन्तरम्। तो गुणान् सिद्धीन् समभ्यस्यन् अनन्तरं गुणान् सिद्धीन् प्राप्नोति। प्राणायामं विना भी, तो प्राणायामं विना तत्र प्राणायामः यदि उत्तमाधिकारिणां कृते यदि चेतसि स्थैर्यं वर्तते, ध्याने सामर्थ्यं वर्तते, धारणायां स्थैर्यं भवति, ध्याने सामर्थ्यं वर्तते, प्राणायामः स्वतः एव भवति। प्राणायामस्य पृथक्तया तत्र न भवति। अस्य कृते ये कश्चित् प्रयोगः अपि वर्तते। एका तूलिका नासिकायाः अधस्तात् नासिकायाधस्तात् संस्थाप्य और तं दूरं दूरं कुर्वन् यदानीं तेषां तन्तूनां गतिः क्षीयते तावत् दैर्घ्यं प्राणस्य भवति। तो कस्यचित् ह्रस्वं भवति, कस्यचित् दीर्घं भवति। तो साधारणतया 12 अङ्गुलपरिमितं प्राणः भवति। तो यदि मनसि स्थैर्यं, चित्ते स्थैर्यं भवति, प्राणानां सञ्चारः अतीव तत्र कैवल्यकुम्भकं नाम यत्र
रेचकः अपि क्षीयते, पूरकः अपि क्षीयते, केवलं कुम्भ इव स्थितिर्भवति। अन्तःपूर्णं बहिःपूर्णं पूर्णकुम्भ इवार्णवे एवं विधः भवति केवलकुम्भकम्। तो केवलकुम्भके कोई केवलकुम्भकं चेतसः एकाग्र्येण स्वतः एव सिद्ध्यति। अतएव उत्तरोत्तरभूमिकासु तमाधिकारिणां यत्र प्रवेशः भवति शक्तिपातादिभिः गुरुणा गृहीतानाम् इष्टदेवतायाः अनुग्रहेण अत्र पूर्वमेव प्रोक्तं गणेशस्य, अंबिकायाः, स्कन्दस्य और शिवस्य पूर्वमेव आराधना भवति। तो भक्तिसंवेगेन अपि प्राणायामादीनाम् अनावश्यकत्वम् एतावता प्रतिपादितम्। तो अनया रीत्यापि सुखं सिद्ध्यति। आसन प्राणायामादि यंत्रणात् त्रोटनं यथा केन क्षेमेन्द्रेण प्रोक्तं आसन प्राणायामादि यंत्रणात् त्रोटनम् अर्थात् तत्र आसन प्राणायामादि यत् बाध्यता भवति तदत्र न भवति। यस्मिन् स्थित्वा भवेदेव अजस्रं ब्रह्मचिन्तनम् आसनं तं विजानीयात् सुखासनं तं विजानीयात् अन्यत् सुखविनाशनम् ये आकर्ण धनुरासनम् और किं भवति ये आसनं शीर्षासनं सर्वांगासनं लतासनं हलासनं मत्स्यासनं कुरुमासनं तत्सर्वं सुखविनाशनम् यस्मिन् स्थित्वा अपि पादप्रसारिकया सुखं शयानः यदि आत्मचिन्तनं भवति तस्य नाम आसनम्। आत्मनि एकः अपरः चिद्विलास इति काव्यं वर्तते तत्र लिखति एकः ये आत्मानन्दनाथ पूर्णानन्दनाथ यतिः नटनानन्दनाथस्य गुरुः पूर्णानन्दनाथः पुण्यानन्दनाथः लिखति यत् षट्चक्रेषु यत्रापि संविदः स्थितिर्भवति तत् आसनं भवति। अस्माकम् अन्तर्यागे भवति स्वमहिम्न्यवस्थानम् एव आसनम्। तो अत्र बाह्यासन प्राणायामादीनाम् आवश्यकता न भवति। यदि योगी विनापि प्राणायामेन क्वचिदपि देशे कृतरोधायां चित्तवृत्तौ स्थित एव तदभ्यसन् स आनन्तर्येण एतान् युक्तान् गुणान् अणिमादीन् लभते। अत्र अणिमादीनां यतोहि सिद्धीनाम् ऐश्वर्यं परमेश्वरस्य समानम् ऐश्वर्यं वैभवं भवति अतएव अणिमादीनाम् आगमे अनादरः न विद्यते। अत्र तु विद्यते ते समाधौ उपसर्गाः व्युत्थाने सिद्धयः इति पातञ्जलः। अस्माकं तु तथा ये ते नीता सदिवरनिमाद्याभिरमरः पुरारातेरन्तःपुरमसेतस्तच्चरणयोः सपर्या मर्यादा तरलकरणानामसुलभा तथा ये ते नीता शतमकमुखाद्या दिविशता तवद्वारोपान्तस्थितिविरणिमाद्याभिरमरः। ये तरलकला होती देवता सर्वे तरलकरणाः भवन्ति। तो येषां भगवत्याः भगवतः साक्षात् परमेश्वर महाकामेश्वरस्य अन्तःपुरस्थितायाः भगवत्याः सपर्या मर्यादा एभ्यः न ज्ञायते। तो यदि इंद्रादिरूपेण अतएव अणिमादिरूपेण इमे परिणताः और भगवत्याः श्रीचक्रस्य भूपरस्य प्रथमरेखायाम् अवस्थिताः इत्यपि कैश्चित् एवम् अस्य श्लोकस्य अर्थः क्रियते। तत्र तत्रास्य चिदिव्यक्तिस्तद्व्याप्तिविषया भवेत् इति बाह्ये स्थिते सर्वम् आकलय्य स्वचक्षुषा सर्वान् पदार्थान् संत्यज्य शिवतत्त्वं समभ्यसेत। मूलनिषेचनेन वृक्षनिषेचनादिवत् पादपादनिषेचनादिवत् यदि मूलं भवति शिवतत्त्वं यदि शिवतत्त्वं सर्वपदार्थान् संत्यज्य केवलं शिव अविनाभाव विमर्शपूर्वकं यदि योगी तिष्ठेत तो तस्य तत्तत् भूमिकासु भूमिकानां जयादिभ्यः या काचन सिद्धयः प्राप्यन्ते ताश्च सिद्धयः अंजसैव प्राप्यन्ते। तत्रास्यचिदि व्यक्तिः तद्व्याप्तिविषया इति बाह्ये स्थिते सर्वम् आकलय्य स्वचक्षुषा स्वबुद्ध्या अर्थात् सूक्ष्मैक्षिकया बाह्यान् परित्यज्य शिवतत्त्वं समभ्यसेत्। यथोक्तक्रमाभ्यासादि यदेद पृथिव्यादि शिवान्तं तत्त्वं प्रतिपद्यते धारणादिना स्वात्मीकरोति तत्रास्य योगिनः
तद्व्याप्तिविषया स्वसंविधिव्यक्तिर्भवति। तत्रापि लिखितं यदि उन्मनी छन्दतन्त्रादौ लिखितं यदि उन्मन्यां योगी अवस्थितः सकृदवस्थितः अपि योगी यदि अधस्तनीयान् भूमिकान् परामृशेत् चेत् तस्य तावदैव सङ्कोचः न भवति। कथं न भवति? ये राज्यसिंहासने अभिषिक्तः मूर्धाभिषिक्तः सम्राट् यदि छद्मवेशेन अधस्तनीयासु भूमिकासु दण्ड तत्र महारथी यद्वा पदाति गज गजारूढ़ अश्वारूढ़ रथी महारथी इत्यादि भूमिकासु अवरूढ़ः सन् छद्मवेशेन यदि पर्यटति चार रूपेण गुप्त रूपेण यदि पर्यटति निशाटनादि विधौ तो तेन तस्य संकोचः न भवति। विपरीतेन यदि कश्चित् पदातिः अश्वारूढ़ः गजारूढ़ः रथी वा यदि राजवेषं धृत्वा राजवत् व्यवहरे चेत् तस्य तु निग्रहः भविष्यति। शिवतत्त्वम् अभ्यासिनः योगी यदि अधस्तनीयासु भूमिकासु अवरोहेत चेत् तत्र अवतरेत चेत् तस्य तत्तद्भूमिकानां सिद्धीनां तस्य लाभः भवति और शिवत्वमपि तस्य न बाध्यते। एवं क्रमाभ्यासाद् यद्यत् पृथिव्यादिशिवान्तं तत्त्वं प्रतिपद्यते धारणादिना स्वात्मीकरोति। अत्र कश्चित् ये शिष्टपरम्परा पुस्तके न क्वापि लिखितं ग्रन्थादिषु न लिख्यते, किन्तु अत्र आसनादिमूलाधारे पृथ्वी तत्त्वे भवति प्राणायामः अप्सु प्राणाः प्रतिष्ठिताः इति उपनिषद्वचनात् स्वाधिष्ठाने प्राणायामः भवति। अग्निः वह्नितत्त्वं रूपतन्मात्रा नाभो भवति तत्र भवति प्रत्याहारः धारणा भवति हृदये अनाहतचक्रे तत्र पंचदश ज्ञानेन्द्रियाणि मनः बुद्धिश्च स्वविषयाणां सह अन्त तत्र द्वादश दलेषु निवसन्ति तत्र अनाहतचक्रे तत्र भवति धारणा ध्यानं प्रत्याहारः धारणा भवति ध्यानं भवति कंठकूपे विशुद्धिचक्रे ध्यानं विशुद्धिचक्रे ध्यानम आज्ञाचक्रे समाधि। तो एवं तो यह आज्ञाचक्रम आरभ्य समयिनां मते मूलाधारात् आज्ञापर्यन्तम् आरोहः न भवति, किन्तु आज्ञाचक्रम् आरभ्य सहस्रारपर्यन्तम् एव तत्र गमागमः भवति। तो एवं तत्र अत्युत्तमाधिकारिणः गुरुणा अनुगृहीता ईश्वरेण अनुगृहीता गुरुणा शक्तिपातादिभिः अनुगृहीता ते साक्षात् शिवतत्त्वे अवस्थिताः सन्तः अधस्तनीयानां भूमिकानाम् अपि सिद्धिं प्राप्नुवन्ति तेषां शिवत्वं च न बाध्यते। तथा हि आदौ पृथिव्यादित्वानां शिवमन्त्रे मन्त्रमहेश्वरं मन्त्रविज्ञानाकलप्रलयाकलैः सप्तभिः शक्तिमद्भिः रेतावतीभिः एतत् शक्तिभिः स्वरूपेण पृथिव्यादीनां सा एकैकस्य पंचदश प्रकारतया एकैकस्य तत्र पृथिव्याः पंच अपां चत्वारि और वह्नेः त्रिस्रः वायोः द्वे और आकाशस्य एक शब्दैगुण आकाशः एवं एकैकस्य पंचदश प्रकारतया जागृतादिभेदेन तत्र जागृतादिभेदेन पंचदश प्रकारेण जागृत स्वप्न जागृत सुषुप्ति जागृत तुरीय तो एवं स्वप्नावस्थायाः चत्वारः सुषुप्त्यवस्थायाः चत्वारः तुरीय जागृत तुरीय स्वप्न तुरीय सुषुप्ति तुरीय तुरीय इति आहत्य तुरीय तुरीय इति इत्यस्य सर्वत्र त्रिषु चतुर्थः तैलवदासेच्यम् इति सूत्रात् अत्र तुरीयातीतस्य एव तावत् अन्यतमत्वं भावयित्वा पंचदश जागृतादि अवस्थाः भवन्ति। पिण्डस्थादिरूपतया च यावती व्याप्तिः तावती तदेवं तावद्व्याप्तिकस्य योगिनः संवित् तावती इत्येवं तत्कामिकतन्त्रे श्रुतं श्रीमतकामकतन्त्रे श्रुतं। तो अत्र कामिकतन्त्रे श्रुतम् अत्र कश्चित् ये किं भवति ये एपिस्टेमोलॉजी इति नामधेयः। मृगेन्द्रतन्त्रं कामिकतन्त्रस्य एव संक्षेपः वर्तते इति पुरा प्रोक्तं, किन्तु कामिकतन्त्रे मूलतन्त्रे अस्य उल्लेखः वर्तते।
मूलतन्त्रे एवंविधा आशयाः काचन श्लोकाः भविष्यन्ति, अत्र तु न सन्ति, अत एव पृथक्तया उल्लिखितम्। बॉबी भट्ट, हाँ जी, बॉबी जी, उच्यतां भगवन्। भवान् किमपि पृष्टुमिच्छति, बॉबी भट्ट जी? नाम स्वामी चरणाय। अच्छा, भवता हस्तम् स्थापितम्। एनं यदि किमपि पृष्टव्यं स्यात् अन्तराले तर्हि अस्य क्लिक् क्रियते। ये स्वामीजी तीर्थ आगताः चेत् शोभनम्। जी स्वामी चरण। भवतां पार्श्वे कम्प्यूटर् वर्तते, मोबैल् वा? मोबाइल वर्तते स्वामी चरण। अच्छा, ये अस्य अधस्तात् एकं हस्तं भवति, एवं हस्ताकृतिः तस्य उपरि टङ्कणेन क्लिक् कृते सति तदानीमेव क्रियते यदानीं किमपि पृष्टव्यं स्यात्। जी स्वामी। तो पृथिव्यादीनां सह एकैकस्य अथ मालिनीतन्त्रे किं लिखितं, शक्तिमच्छक्तिभेदेन धरातत्त्वं विभिद्यते। शक्तिमत् शक्तिमत् शक्तिभेदेन धरातत्त्वं, वे शक्तिमान् शक्तिः इति भेदेन धराशक्तिः तत्र धारणात् धरा भवति इति उपरि उक्तं। तस्मिन् धरातत्त्वं विद्यते स्वरूपसहितं, तच्च विज्ञेयं दशपञ्चज। शिवादि सकलात्मान शक्तिमंत प्रकीर्तिता तत्शक्तयश्च विज्ञेया तद्वदेव चक्षणे एवं जलादिमूलान्तं तत्त्वभ्रातमिदं महत् पृथक् भेदैर् इमैर्भिन्नम् इत्यादिभिः एकैकस्य तत्त्वस्य अवान्तरभेदा तेषां च शक्तिः पृथिव्यादीनां शिव मंत्र महेश्वर मंत्रेश्वर मंत्र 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 अर्थात सकलः प्रलयाकलः विज्ञानाकलः भवति क्व यत्र शुद्धविद्यायां मंत्रेश्वरः तत्र ईश्वरः और मंत्रमहेश्वरः सदाशिवे मंत्रमहेश्वरः भवति, मंत्राः भवन्ति शक्तितत्त्वे और शिवतत्त्वे। एवं पृथिव्यादितत्त्वानां और अतः पृथिव्यादि आकाश तत्र पृथिवी तत्त्वं भविष्यति शुद्धविद्यायां, तत्र भवन्ति सकल प्रलयाकल विज्ञानाकलः और ईश्वरः अपतत्त्वं भवति। अपतत्त्वं कः भवति? अपतत्त्वं भवति ईश्वरे ईश्वरे मंत्रे अपतत्त्वं वह्नितत्त्वं मंत्रेश्वरे और अर्थात ईश्वर तत्वे सदाशिवे मंत्रमहेश्वरः भवति शक्तितत्वे और वायुः शिवः भवति आकाशः। स्पष्टं जातम्? हाँ जी, तदेवं तावद्व्याप्तिकस्य योगिनः संवित् तावती इत्येवं श्रीमत्कामिकतन्त्रे श्रुतम्। तद्बाह्यं तस्मिन् स्थिते सर्वं वस्तु स्वदृग्गोचरतां प्राप्तं बुद्ध्वा शिवव्यतिरिक्तान् सर्वानेव तान् पदार्थान् सर्वाध्वपर्यन्तवर्ति शिवपदप्राप्तिहेतुत्वात् विद्याप्रभृतीं त्यक्त्वा शिवतत्त्वम् अभ्यसेत तदेकनिष्ठः स्यात्। यथा गुडपिण्डस्यैव मधुरतां न मुञ्चति। गुडपिण्डः इक्षुरसः तस्य किं राव इति नामधेयः निर्मीयते, तस्य गुडपिण्डं निर्मीयते, तस्य शोधनेन सिता निर्मीयते, सिकता ये चीनी इति पदवाच्यं, तस्य पुनः प्रविगालनेन तस्मिन् ये श्रीखण्ड किं भवति तस्य नाम नागरखण्ड ये मिश्री इति पदवाच्यं निर्मीयते। तो गुडपिण्डस्यैव यथा शिव इक्षुसारस्य इक्षु रसस्य माधुर्यं सर्वं व्याप्नोति, एवं शिवादि धरण्यन्तान् तत्त्वान् शिवः अधितिष्ठति। शिव एव एतेषाम् अवशिष्टान् पञ्चत्रिंशत् तत्त्वरूपेण स्वात्मानं विभर्ति। अत एव यः पूर्वमेव शिवतत्त्वस्य अभ्यासीनः शिवतत्त्वम् अभ्यसति
तस्तदेकनिष्ठः स्यात्। हेयान् पदार्थान् सन्त्यज्य त्वधस्तनीयेषु मायादस्तनीयासु भवन्त्येव हेया ते भवन्ति तत्र शून्यप्रमाताराः। और तत्र मायिकत्वात् तेषां तुच्छत्वं तु आगमिकैरपि स्वीक्रियते, न केवलं वेदान्तिभिः। माया तस्य कार्याणां तुच्छत्वं सर्वत्र स्वीक्रियते। उपरितनानां वैशुद्ध्यविद्यामारभ्य शक्तिपर्यन्तानां शक्तिषु पृथक्तया न उपास्यते। शक्ति विमर्शशक्ति अपि शिवा विनाभिर्भूता। तदनन्तरं स्वातन्त्र्यशक्ति शिवेन विना अविनाभूता भवति। तस्य ज्ञान इच्छा क्रिया इत्यादि प्रसरः तस्य एकैकस्य यदि तत्तत् कामना भेदेन तावत्तेव फलं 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 वितरति। तो शिवः सर्वमूलत्वात् शिवमेव तावत् कथं न आराधयेत्। तत्र शिवतत्त्वम् अभ्यसेत् अर्थात् स्वात्मा भेदेन विमृशेत। अत्र शिवतत्त्वस्य अभ्यासः एव आत्माभेदेन विमर्शः। हेयान् पदार्थान् सन्त्यज्य, ये अस्मिन् आचमनमन्त्रे भी आयाते। मायान्त तत्त्वे सदहं शिवोऽहम्। मायांत तत्वे पृथिव्यादि माया पर्यंतानां ये मायाधस्ते शून्य प्रमातृत्वं यद्वा तेषां संकुचित प्रमातृत्व कंचुक पंचकादि परिचिन्नत्वं मयि नास्ति। मायांत तत्वे सदहं शिवोऽहं शक्त्यंत तत्वे चिदहं शिवोऽहं। शुद्ध विद्यामारभ्य शक्ति पर्यन्तं चिन्मात्रं भवति तद्भवति तच्च शिव एव शिवोऽहं। शिवान्त तत्वे सुखदः शिवोऽहं मतः परं पूर्णमनुत्तरोऽहम्। एवं यतः परम पूर्णमनोत्तरोऽहं देशकवाग उपदेश विनश्यत मंत्र देह विनश्यत शून्य विकल्पः अद्वय बोध सुखैक स्वरूपः अद्य शिवोस्मि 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 इति विमृशेत्। अस्य नाम भवति शिवतत्त्वस्य अभ्यासः। हे अन्पदार्थान् सन्त्यज्य इति पाठे स्पष्ट एव अर्थः। शिवदर्भान् समातिष्ठन् प्राणायामादिकान् अपि जहाति जन्तुर्यः प्राणान् शशिवत्वं प्रपद्यते। बॉबी भट्ट जी होता श्रीमद्भागवतं ज्ञायते न पंग तत्र भवति ये भवतापि ज्ञातुम् असुतृपयोगिनां भयतोऽप्यसुखं भवतः अनपगतान्तकादनधिरूढ पदात् भवतः। मैं शर्मा महाभागा एवम् आचार्य। ये केवलं प्राणमात्रम् असुतृपयोगिनः केवलं प्राणायाममात्रे तृप्ताः सन्ति और ततो उपरि तनासु भूमिकासु अनारूढा ते भवन्ति कुयोगिनः। असुतृपयोगिनाम् उभयतोऽप्यसुखम्। ये प्राणायामादि आयासः अपि घूर्णनिपीडनम् और किं तेषां कण्ठा ये श्वासावरोधजन्यं तेषां किं भवति कष्टं भवति। तम विद्यात् दुःख संयोग वियोगम योग संगीतम। नहीं अस्य ये वेदस्तुति इत्यस्मिन् वर्तते शोधभाव। एवं तदेव तत्र गीतायां योगस्य लक्ष्यं यं लब्ध्वा सा परं लाभं मन्यते नाधिकं तप। विद्यात् दुःख संयोग वियोगं योग संगीतम्। अन्यथा ये दुःख संयोगस्य यः वियोगः तस्य नाम भवति योगः। सत्यवाचार्य। अस्य तर्हि एव उक्तम् असुतृपयोगिनः ते कुयोगिनः अभवन्। सत्यं। प्राणायामैकपर्यवसिताः योगिनः असुतृपयोगिनः असुतृपयोगिनाम् उभयतोऽप्यसुखं भवतः। उपरितनासु भूमिकासु आरोढुं न शक्नुवन्ति। एवम्। उभयतोऽप्यसुखं भवति अनपगतान्तकादनधिरूढ पदात् भवतः। यद् भवतः अपगतान्तकाः अर्थात् ये भवतां ये यद्गत्वा न न निवर्तन्ते तद् धाम परमं मम तस्मिन् धामनि अपि तेषां प्रवेशः नास्ति। तत्र आचार्यशङ्करेण तु स्वभाष्यादौ असुरा एव प्रोक्तम्। असुषु रमन्ते इति असुराः असुषु प्राणेषु रमन्ते इति असुराः। मन्यशक्तिवन्तः भवन्ति प्राणशक्तिमन्तस्तु भवन्ति किन्तु आत्मवन्तो न भवन्ति। न भवन्ति। देह परिमित प्राण स्वीकारात् ये केचन ये वैष्णवैकदेशिनः देह परिमित
देह परिमित प्राण स्वीकारात् और किं भवति मगारकूटो ईश्वर प्रवेश अनङ्गीकारात् त्रिदण्डमतं त्रिदण्डिनः जनेभ्योऽपि अपकृष्टा ज्ञेया इति भगवतः भाष्यकारेण। इदानीं तु कलह एव स्यात् यदि एवं कश्चित् ब्रूयात्, किन्तु मूले भगवता भाष्यकारेण स्पष्टमेव लिखितं। तो ये असुषु एव परिमिताः ते भवन्ति असुराः। किन्तु ये शिवगर्भान् समातिष्ठन् प्राणायामादिकान् अपि जहाति। ये न केवलं प्राणमात्रम् एव ये पर्यवसिताः, प्राणायाममात्रैक पर्यवसिताः, किन्तु ये शिवनिष्ठाः सन्तः प्राणम् अपि परित्यजन् प्राणायामम् अपि न कुर्वन्ति, स शिवत्वं प्रपद्यते, तस्य शिवतत्त्वस्य व्याप्तिर्भवति। अन्यथापि आसनप्राणायामयोः केषाञ्चित् मते धारणायाः अपि बहिरङ्गत्वात् अन्तरङ्गासु भूमिकासु आरूढानाम् अनावश्यकत्वम् अकिञ्चित् कर्तृत्वम् इति केषाञ्चित् मतं वर्तते। तो एतावता विरमामः तावत्। ओम नमो हम पदार्थाय लोकानां सिद्धिहेतवे सच्चिदानंदरूपाय शिवाय परमात्मने। ओम नमः शिवाय सततं पंचकृत्य विधायिने चिदानंद घन स्वात्म परमार्थावह। अच्छा, नारायण। चरण कमल दे